चरितस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाककुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्ते प्रसन्नं श्रीदुर्गादेव्यै नमः। देवानां च पुरन्दरे तत्रासुरै महावीरे देवसेनं पराजितं जित्वा च सकर्मयोनिं प्रजापतिं पुरस्कृत्य गतस्तत्पुरीर्देवीमयितमयागता सर्वे देवते महेशेन दुरात्मा वदस्तस्य विचिन्तताम् एत्थं निवसम्य देवानां वाचांसि मधुसूदना चकारकोशंवश्य भ्रुकुटीकुटलालनो ततोऽधिकोटिगूढश्च चक्रिणो वदनत्तदा निश्चक्रामहत्तेज ब्रह्मणा शङ्करश्च च अन्येषां चैव देवानां शक्राधीनं शरीरतः निर्गतं सुमहत्तेजं तच्चैकं समिगच्छत अतीवतेजसा पूता ज्वलन्तमिव पर्वता जयदशस्ते सुरस्तस्त ज्वालाव्यक्तिदिगन्तरम् अतुलं तदत्तेज सर्वदेव शरीरजम् एकस्तं तद्भण्डारे व्यक्तलोकात्ययन्तु स यदभूच्छं धवन् तेजस् तेनाजायत तन्मुखं याम्येनं च भवन् केशा बाहवो विष्णुतेजसा शाम्बेन स्तनयोर्योग्मं माध्यं चन्द्रेण चाभवत् वारुणे च जङ्घोरो निचम्बस्तेजसा भुवा ब्राह्मणस्तेजसा पादो तदङ्गुल्यतेजसा वसूनां च कदङ्गुल्यात् भवेरेण च नासिका तस्य सुदन्त सम्भूता प्रजापत्येन तेजसा नयनयं तृतीयं जघ्रे तथा पावकतेजसा भुवौ च सन्देहस्तेजात् श्रवणानलयश्च च अन्येषां चाधिकारांश अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजोराशिषमुद्भवं तं विलोक्य मुदं प्रापो अमरा महिषार्दिता शूलं शूलादिनिष्कृष्य ददौ च शक्ति ददौ तस्यै हुतासना मरुतो दत्तवर्षापं बाणकोणे तथेश्वरी वज्रप्रजापतिश्च क्षमालं ददौ लम्बाकमण्डलो समस्तरोमिकोपेषु निजरस्मिन् दिवाकरा कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् शिरोदश्चमलं धारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्नं तथा शोभ्यं केयूरां सर्वनामसु नृपदो विमलो तद्वत् गेवीयकमुत्तमम् अङ्गुलीयकरत्नानि समस्तासङ्गलेषु च विश्वकर्मा ददौ तस्यै वर्षं चातिनिर्मलम् अस्तन्यैकरूपाणि तथा विद्यं च पङ्कजं दर्शनम् अमलान् पङ्कजं माला शिरस्योदपि चापरम् अर्धधरस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च दावाशून्यं च सूर्या पानपत्रं धनाधिप शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै धत्तेया पृथिवीमिमाम् अन्यैरपि सुरैः देवी भूषणैरायुधिः सदा सम्मानिता ननादुच्चै सत्यहासं मुहुर्मुहुः तस्य नादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभो चक्षुः सकलालोकान् समुद्राश्च च काम्परे चचालवसुधा चेदु सकलश्च महीधरा जायेति देव्यास्तमुदा तामुचो सिंहवाहिनीं तुष्टभूर्मुनयश्चैनां भक्तीनां वर्तमूर्तया दृष्ट्वा समस्तं संक्षुब्धं ते लोकममरालया सन्नद्धाखरसिन्यस्ते शमस्तस्थूलुधायुधा आकमेदते कोधा दावस्य महिषासुरा अभ्यधावत तं सद्गं रसुरैरसुरैरसुरैर्वृता शारदर्श च तो देवी
त्यक्तलोकचयन्तु सा पादाक्रन्तं न ध्रुवं कीरीतोल्यकृताम्बरं क्षोभिताशेषपातालं धनुर्जानेषु नेनितं दिशो वजसहस्रेण श्रवन्ताद्याप्तसंस्थितं ततो कवति युद्धं यया दिव्यं सुरद्दिशं सहस्रै बहुधा मुक्ति दादीपितदिगन्तरं महिषासुरसेनानिश्चिक्षिराख्यो महासुरा युधे चामरश्चान्यन् चतुराङ्गबलान्वितः दधनामियुतैषद्भिर्युतैः दशिलोमा महासुरा कयुतानां सतैषद्भ्यो भास्करो युधे रणे गजवाजी संयुगे तत्र रथानं तरिवारिता अन्ये च तत्र युतसो रथनाङ्गैर्विता युधे संयोगे दिव्या सह तत्र महासुरा कोटिकोटिसहस्रेषु रथानं दन्तिनं तथा भयानं चाविते युद्धे तत्राहुर्महिषासुरा तोमरैर्भिन्डिपालैश्च शक्तिर्भिर्मुसलैः सदा युधे संयोगे दिव्या खड्गैर्पाशुपट्टिशैः केचिच्चिक्षुशक्ति केचिस्पाशस्तथा परे देवी खड्गप्रहारैस्तु एतं हन्तुं प्रचक्रमो शापि देवी ततस्थाने शस्त्रस्थानि चण्डिका लीलेर्प्रदच्छेजा निरसस्तात् अनयस्तानना देवी स्तूयमाना सुरर्षभिः मुमुचासुरदेहेषु शस्त्रस्थानि चेश्वरी शोभिकुड्डोधर्षरो दिव्यावाह्निकेसरी चचारासुरसैन्येषु वनश्वेव हुतासना निःश्वासन्नोचेयंसा युद्धमाना रणिम्बिका तायेव सद्या सम्भूता गणाशतसहस्रशा युधे परशुभिर्भिण्डिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युक्तव्यंहिता अवादयस्तपटयान् गणाशङ्कस्तथा परे मृदङ्गश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिविष्टवे खड्गादिविश्वसहस्रोनजघान महासुरान् पातयामास चैवान्यान् घण्टास्वानविरोहितान् असुरान् विपासेन बद्ध्वा चान्यन् निकर्षय केचिद्विधाकिता तीक्ष्णैः खड्गपातैस्तथासुरैः विपोदितानुपातेन गदया भविष्येदिते वेमुष्टकेशमुतरं मुशलेन वतं नतः केचिन्न पतिता भूमौ भिन्नाशूलेन वक्षसि निरन्तरासलौघेन केच्वा केचिद्रणाजिरे सेनानुकारेण स्त्राणान् मोहतस्य दशादना केषाञ्चिद्बाह्यवश्छिन्न छिन्नगीवस्तथा परे शिरंसि विदुरन्डेशा मन्ये मध्ये विदारिता विच्छिन्नजगवस्तपरे हेतुर्व्यं महासुरा एकभावाक्षि चरणा केचिद्दिव्या दुधाकिता छिन्नेऽपि चान्यशीर्षा पथिता पुनरुत्थिता कबन्धायुर्दिव्या गृहीतपरमायुधैः निन्दितोच्चा परितत्ता युद्धे तुर्यालयाश्रिता कबन्धाश्चिन्नशीर्षा खड्गशक्तिस्तपाणया तिष्ठतिष्ठन्ति भाजन्तो देवी वन्ये महासुरैः पतितैरतनागैश्च दशुरैश्च वसुन्धरा आगम्य स भवत्रत्र यत्राभूर्महारण शोणितो विमहानाद्या साध्यष्टस्तपितुष्टभो मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यं मसुराणं तथाम्बिकं निन्नेचयं यथा वन्ये गणचारो महाचयं सा च सिंहो महानादा मुत्सजन्ते केशवा शरीरेभ्यो मरादीनां मसून्निविवचिन्वते दिव्या गणेशति तत्र यत्ता युद्धं तुमासुरैः यथैष तुष्टो देव्या पुष्पवृष्टिमुचोदिभिः ॐ जय जय श्री मार्कण्डेय पुराणे श्रावणिके